सत्यामृतं दिवे विवादोद्भवुदय पुरुषः आदोषेः भवतुनः ततो विद्वांसकामसागने अवे ततो विराजनाय संविराजो हरिगोरखासदातो अतिरिक्तसपत्सा भूमिमतो ब्रह तस्मान्यन्या सर्वभूता पशुस्ताक्षक्रे सर्वहोतरितः सामान्यतीरे ठन्ना बुद्धितीरे समाजायत तस्मात् अजायत तदेके नो अजातः भावो हरितीरे तस्मात् जातः अजावयः संजनं वरहि पुरुषान्तातमग्रतः तेन देव अजयन्तसाध्या लेखयसति सद्गुरुभं जगदहो बाहो के मारो पादा उचित ब्रह्मणोस्य मुखमा बाहु राजन्यः कृतः पूरो तदस्य द्वैस्यः पद्भाग्वं सोत्रो अजायत तस्य मुखात् कतिरजायत समवर्तत पुण्याम्भो निर्देशः रोत्रातः लोकान् न कल्पयान्न यत्पुरुषेण हविषा देवा जन्मतान् मतां पशन्तो शास्त्रे कृष्णविद्मः सरस्वती सप्ताश्यास परिधयस्मृः सप्तसमेतः कृताः देवा जगन्नाथ अवर्णन् गुरुखं पशुम् जगने राजन्नामायत तदेवास्तानि सन्नाते हनाकम् सतन्त यत्र पूर्वे